भो नमो नमः आयुष्यभ्यश्च भो नमो नमस्तिष्ठभ्यो धामभ्यश्च भो नमो नमः नमः स्वभाभ्यस्वभापतिभ्यश्च भो नमो नमो वश्येभ्यो अश्वपतिभ्यश्च भो नमः नमः आभ्यादिनीभ्यो विविध्यन्तेभ्यश्च भो नमो नमः नमः उगनाभ्यस्रगम् अनेभ्यश्च भो नमो नमः गुत्सेभ्यो गुत्सपतिभ्यश्च भो नमो नमः व्रातेभ्यो व्रात सेनाभ्यस्य राजभ्यश्च भो नमो नमः क्षत्रुभ्यश्च ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः प्रत्युष्टेभ्यः निषादेभ्यश्च भो नमो नमः मृगजेभ्यश्च भो नमो नमः स्वभ्यस्वपतिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सुधिकण्ठाय च नमः कभद्दिने व्यक्तकेशाय च नमः सहस्राक्षाय च सुपतन्वने च नमो गिरिशाय च सुभीष्ठाय च नमो भीरुष्टमाय शोषमते च नमो अश्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अघ्रियाय च प्रथमाय च नमः आशवेशाधिराय च नमः शीघ्रियाय च स्मीभ्याय च नमः योम्याय च वस्मन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोऽप्याय च प्रतिसव्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खर्याय च नमः श्रोत्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय चासुरधाय च नमः सूराय च वभिन्दते च नमो वर्मिने च वरोधिने च नमो भिल्मिने च कवचिने च नमः श्रुताय च स्तुतसेनाय च नमो दुग्धाय च हनन्याय च नमो विष्णवेशप्रभुषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने शेषधिमते च नमः श्रीष्णेतवे चायुधने च नमः स्वायुधाय सुततन्मने नमः श्रुत्याय च वद्याय च नमः काट्याय च वीट्याय च नमः सूत्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्षाय च नमो भेद्याय च विद्युत्याय च नमः इन्द्रियाय च वद्याय च नमो वाक्याय च रेश्म्याय च नमो वास्तुव्याय च वास्तुवाय च अरोम हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शिंगाय च वशुमतये च नमो उग्राय च भीमाय च नमो अग्रे मधाय च घोरे मधाय च नमो अग्रे च हनीयसे च नमो वृक्षेभ्यः हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च गौर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च चोत्तरणाय च नमः आधार्याय च अनाध्याय च नमः शुष्ण्याय च प्रेम्याय च नमः सिगत्याय च प्रभात्याय च नमः उरज्याय च प्रमत्याय च नमः दिगुंसिलाय च क्षयनाय च नमः कबद्धये च पुनस्तये च नमः घोष्ण्याय च भृष्ण्याय च नमः स्थल्याय च गेज्ञाय च नमः काट्याय च गह्वरेष्ठाय च नमो ऊर्ध्व्याय च भ्रेष्ण्याय च नमः पाकं सव्याय च रस्याय च मश्रुत्याय च हरित्याय च नमो लोभ्याय च रव्याय च नमः ऊर्याय च सूर्याय च नमः भक्मन्याय च पन्नसद्याय च नमो बभ्रमाणाय च विद्धते च नमः आज्ञिधते च प्रत्युदते च नमो भक्तिरिकेभ्यो देवानागुमृधयेभ्यो नमो क्षेनकेभ्यो नमो विचिह्नत्वेभ्यो नमः आनिर्हतेभ्यो नमः आमीभत्वेभ्यः द्रापे अन्द्रहस्पते दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्माधवोजेषां कुञ्जनामवतु यातेः निर्मेढुष्टमहस्ते बभूवते तनुः तया तनो शिवा रुद्राः वेशजी शिवा रुद्रस्य वेशजी तया नो मृडजीवसे इमां रुद्राय तपसे कबद्धिने क्षेद्वीराय नमस्मेते अस्तु रक्षा च नो अतिदते बभ्रूः यथा जनः शर्म यच्छद्विवरः श्रुहि श्रुतङ्गर्धसुभं यवान् मृगन्न भीमहृतमग्नमुग्रम् प्रणाय रुद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणोर्ध्रस्य हेतुर्वणक्तुपरिद्वेगस्य धर्मदिरगायोः
अवस्थिरामगवद्भस्मनुष्ममेध्वस्तोकायतनयाय मृडय मीडुष्टमशिवतमः शिवो नः सुमनाभव परमे वृक्षाय धन्यधाय वृत्यं वसान आदरविनागं विभ्ररागहि विजरितविलोहित नमस्ते स्तवदः यास्ते सहस्रकं हेदयोन्यमस्मन्निवबन्धुत सहस्राणि यो रुद्रादिभूम्याः तेषां सहस्रयोगमेव धन्वानि तत्मसि कुमार्धेभ्यो पृथिव्यां निवेशामन्नं मातो वर्षविषभस्तेभ्यो दश प्राचेदश दक्षिण दश प्रदीची दशोदीची दशोद्वा स्तेभ्यो नमस्ते नामृयन्दे जुष्मोयुक्तन वेष्टितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् गुरुवार्ममुखवन्दनां मृक्षोर्मुक्षीयमामृतादो योरुद्रोऽप्सुभवोषधीषु यो रुद्रो विश्वा भुवनाविवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमयुर्मुक्ताशा मृक्षोऽमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा प्राणानां गन्धरसरुद्रो मारिषाङ्गनः तेनान्येनाप्याजस्व नमो रुद्राय विष्णवे मृत्युं मे पाहि सदा शिवो अग्ना विष्णो तथेतसे मावद्भक्तभाग्यरः जम्बेर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयजश्च मे प्रसजश्च मे धीजश्च मे पृगश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे ज्योतिश्च मे शुभश्च मे प्रातश्च मे बाणः चमे ध्यानश्च मे जुश्च मे चित्तश्च महाधि यम्मा फोर्स పెంచాలి चित्तञ्च महाधीरञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे स्तोत्रञ्च मे दक्षश्च मे बलञ्च महोजश्च मे सहश्च आयुश्च मे धराच आत्मा च मे धनुश्च मे सर्वच मे वर्म च मे ज्ञानि च मे स्थानि च मे भरोगं च मे शरीराणि च मे ॐ ज्येष्ठञ्च महाधिपत्यञ्च मे मन्युश्च मे भामश्च मे भश्च मे वच्च मे जीवा च मे महिमा च मे महिमा च मे भस्मा च मे दाभ्याश्च मे वृद्धञ्च मे बुद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे तदच्च मे वशश्च मे कृशश्च मे क्रीडा च मे मोदश्च मे ध्यानञ्च मे जनिष्यमानञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वैद्यञ्च मे भूतञ्च मे भविष्यञ्च मे सुगञ्च मे सुमधञ्च मे आर्धञ्च मे अर्थश्च मे कृत्तञ्च मे युक्तिश्च मे मतिश्च मे सुमतिश्च मे ओम संजमे मयस्तमे प्रियंतमे रुकामस्तमे कामस्तमे सौमनसस्तमे मध्वंजमे श्रेयस्तमे वस्यस्तमे यशस्तमे मगस्तमे प्रविणंजमे युक्तातमे धत्तातमे क्षेमस्तमे कृतिस्तमे विस्वंजमे महस्तमे संविस्तमे ज्ञात्रत्तमे शूस्तमे त्रिशूस्तमे श्रीरंजमे नियस्तमे अर्धंजमे अमृतंजमे लक्ष्मणजमे नारदस्तमे दीवादस्तमे दीर्घायुक्तंजमे नभिद्रंजमे भयंजमे सुगंजमे शिवंजमे शूषातमे सुधरंजमे चोक्तमे सौप्रदातमे मयस्तमे रसस्तमे घृतंजमे सुवीरस्तमे पुष्टंजमे पुष्टिस्तमे गुरुतमे बहुतमे भूरिस्तमे पूर्णंजमे पूर्णतगंजमे क्षतिस्तमे गोयवास्तमे अन्नंजमे क्षुस्तमे भेहयंजमे यमा आस्तमे माषा आस्तमे विला आस्तमे बुद्ध्वास्तमे गोधूमा आस्तमे वसुरा आस्तमे प्रियंगवस्तमे नवस्तमे श्यामा आस्तमे नीलानामास्तमे ओम अस्माकमे मृत्तिकाकमे गणेशकमे पर्वतास्तमे चिकदास्तमे वनस्पतयस्तमे रज्जकमे शेषज्ञमे तपस्यमे श्यामज्ञमे लोहज्ञमे कृष्णमहावस्तमे हीरदस्तमघोषदयस्तमे कृष्णमध्यञ्जमे कृष्णमध्यञ्जमे घ्राम्यास्तमे विज्ञेन रूपन्तां गर्भात्समे वंसात्समे द्रवीचमे द्रव्यवासमे द्रव्योहितमोक्षाचमोषाच ममायुर्यज्ञेन कल्पता पमानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पता चक्षुर्यज्ञेन कल्पता दुस्तोत्रं यज्ञेन कल्पता मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां लिङ्गो यज्ञेन कल्पताम् एकादमे तिस्रस्तमे पञ्चदमे सप्तदमे नवदमे एकादशदमे त्रयोदशदमे पञ्चदशदमे सप्तदशदमे नवदशदमे एकविंशस्तमे त्रयोविंशतिस्तमे चतुष्टमे अष्टौतमे द्वादशतमे षोडशतमे विंशतिस्तमे अष्टाविंशतिस्तमे द्वात्रिंशत्तमे षड्विंशत्तमे चत्वारिंशत्तमे चत्वारिंशत् ओम हिरण्यलिंगाय नमः ओम सुवर्णलिंगाय नमः
ఓం दैवलिंगाय नमः ఓం భవలింగాయ నమః ఓం సర్వలింగాయ నమః ఓం శివలింగాయ నమః ఓం కదలింగాయ ఓం పరమలింగాయ నమః ఓం పరమలింగాయ నమః Thank you.